Mantrapushpam page 102 Medha Suttam. Om Shri Gurubhyo Namaha Harihi Om Yaschandasa Vishavo Vishwarupah Chandabhyadhyamrita Sambhavuva Samindro Medhaya Asrinatu Amritasya Devadharanam Bhuyasam Shariram Me Vicharsanam Jivha Me Madhumattama Karnabhyam Bhuri Visruvam Brahmana Oshoshi Medhaya Pihitah Shrutam Me Gopaya Om Shanti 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 Hari Om Medha Devi Jusamanana Agas Visvasi Bhadrasu Manaskamana Svayajustanutamana Durukta Brihatta Dema Vidati Shuviraha Svayajusta Rishivil Bhavati Devi Kaya Brahma Gatasri Rutakvaya Svayajustaschitram Vindati Vasushano Jushasvadravinathamedhe Medham Mahindro Dadhatu Medham Devi Saraswati Medham Me Astina Bhuvavadhattam Pushkarasraja Apsarasu Daya Medha Gandharvi Sujajanmanaha Devi Medha Saraswati Sama Medha Suravirjushatara Swaha Medha Suravir Vishwarupa Hiranyavarna Jagati Jagamya Urjaswati Payasa Pinnamana Sama Medha Sukrati Kayushanta Mai Medha Mai Prajam Mai Agnistejo Dadhatu Mai Medha Mai Prajam Mai Indra Indriyam Dadhatu Mai Medha Mai Prajam Mai Surjo Rajo Dadhatu Om Hamsa Hamsaya Vidmahe Paramahamsaya Dhimahi Tanno Hamsa Prachodayat Om Sahana Bhavatu Sahana Bhunaktu Sahaviryam Karavavai Tejasvinavadhitamastu Ma Vidvishavai Om Shanti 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 Hari Om Stottamala page 192 Sri Ramakrishna Suprabhata Nothing by 300 Om Dharmasya Hanimabhita Parikeshta Shikram Kamar Pushkar Iti Pratite Samrithe Grameshu Viprasadane Navijata Deva Sri Ramakrishna Bhagavan Tava Suprabhatam Valde Samadhanubhava Sitapakshivantim Chandre Samena Patale Samavapiyena Ishyaika Vedana Sukham Shivaratri Kale Sri Ramakrishna Bhagavan Tava Suprabhatam Nana Vidhanai Sanatana
तव सुप्रभातम् हे कालिकापदसरोरुहकृष्णभृङ्ग मातुः समस्तजगतामपि शारदाया ऐक्यं ह्यदर्शितरसा परमं त्वयैव श्रीरामकृष्ण भगवन् तव सुप्रभातम् राखालतारक हरिंश्च नरेन्द्रनाथम् अन्यान् विशुद्धमनस शशिभूषणादि सर्वज्ञ आत्मवरुणं त्वमिहानुशासि श्रीरामकृष्ण भगवन् तव सुप्रभातम् नित्यं समाधिज सुखं निजबोधरूपम् आस्वादयन् तव पदे शरणागतांश्च आनन्दयन् प्रशमयन्नुपतिष्ठशीघ्रम् श्रीरामकृष्ण भगवन् तव सुप्रभातम् शीघ्रेत्य पापमखिलं शरणागतैर्य आजीवनं बहुकृतं दयया स्वदेहि तज्जातखेदनिवहं सहसेष्मनाथ श्रीरामकृष्ण भगवन् तव सुप्रभातम् प्रातः प्रणामकरणं तव पादपद्मे संसारदुःखहरणं सुलभं करोति मद्वेति भक्तिभरिता प्रतिपालयन्ति श्रीरामकृष्ण भगवन् तव सुप्रभातम् गातुं स्तुतिस्तव जना अमृतायमाना सम्प्राप्य दर्शनमिदं तव पादयस्यो धन्या नरेश भवितुं मिलिता समीपम् श्रीरामकृष्ण भगवन् तव सुप्रभातम् छन्दाय दर्शनसुखं शरणागतेभ्यो मोहान्धकारमखिलं त्वमपाकुरुष्व ज्ञानार्कभक्तिजलधे सकलार्तिहन्तः श्रीरामकृष्ण भगवन् तव सुप्रभातम् आहैतुकीर्तिकरुणा किल ते स्वभावो दुष्टा कठोरहृदया अपि ते भजन्ते त्वामेव सर्वजगतां जननी प्रपात्री श्रीशारदेश्वरि रमे तव सुप्रभातम् सुप्तां स्तु भारतजनान् स्ववचं प्रहारै उद्बोधयन् विवशयन् निजधर्ममार्गे प्रोत्साहयन् परमतं प्रकटीकरोषि वीरेश दत्तमहिमं तव सुप्रभातम् श्रीरामकृष्ण भगवन् तव सुप्रभातम् Sri Saraswati Stotram 105 150 নতুন বই 271 मुनिवृन्द गजेन्द्र समाना
श्रीमद्भगवद्गीता सप्तम अध्याय। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन् मां वेत्ति तत्त्वतः भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कार इति यं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्तन्यां प्रकृतिं विद्धि मे परां जीवभूतं महाबाहो य एतं धर्तते जगत् एतद्योनीनि भूतानि सर्वाणि तोपधारय अहं कृष्णस्य जगत् प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं शूद्रे मणिगणा इव रसोऽहं सुकौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दे पौरुषं रुन्द्रगन्धः पृथिव्यां च तेजश्चास्मि विभावसो जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु वेदं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धभूतेषु कामस्मि भरतर्षभ ये चैव सात्विका भावा राजसस्तामसस्यये मत्त एवेति तान् विद्धि नत्वहं तेषु ते मयि त्रिविधगुणमयैर्भावैर्देवी सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवीहेषा गुणमयी मम माया दुरत्वया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते न मां दुष्कृतिनो मूढा प्रपद्यन्ते नराधमाः माययापहृतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जना सुप्रीतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽर्थम् अहं स च मम प्रियः उदारः सर्व एवैते ज्ञानी तात्मैव मे मतम्
संस्थितः सहयुक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मासु दुर्लभः कामैश्चैश्चैरितज्ञाना प्रपद्यन्त्यन्यदेवता तं तं नियममस्थाय प्रकृत्या नियता स्वया यो यो यं यं तनुं भक्तः श्रद्धयार्जितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् श्रद्धया श्रद्धया युक्तः अस्य राधारमंहति लभते च ततः कामान् मयैव विहितान् हितान् अन्तवन्तो फलं तेषां तद्भवत्कल्पमेधसाम् देवादेव जयो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यते मामबुद्धयः परं भावं न जानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाश सर्वस्य योगो माया समावृतः मूढयमयाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यामि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां तन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रता जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मं कर्म चाखिलम् साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगनाम सप्तमोऽध्यायः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् संगीत संग्रह 46 केशो मां कीला पानी केशो मां कीला पानी केशो मां कीला पानी केशो मारो केशो तेरा सदैव केशो मारो केशो तेरा सदैव
ठीक आहे